श्री हनुमान आंजनेय स्तोत्र शतनाम स्तोत्रम्। आंजनेयो महावीरो हनुमान मारुतात्मजः। तत्वज्ञान प्रदः सीता देवी मुद्रा प्रदायकः। अशोकवनिकाच्छेत्ता सर्वमाया विभञ्जनः। सर्वबन्ध विमोक्ता च रक्षो विध्वंसकारकः। परविद्या परिहारः परशौर्य विनाशनः। परमंत्र निराकर्ता परयंत्र प्रभेदकः। सर्वग्रह विनाशी च भीमसेन सहायकृत्। सर्वदुःखहरः सर्व लोकचारी मनोजवः। पारिजातद्रमूलस्थः सर्वमंत्रस्वरूपवान्। सर्वतंत्रस्वरूपी च सर्वयंत्रात्मकस्तथा। कपीश्वरो महाकायः सर्वरोगहरः प्रभुः। बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः। कपिसेनानायकश्च भविष्यच्चतुराननः। कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान्। संचलद्वाल सन्नद्ध लंबमान शिखोज्ज्वलः। गंधर्व विद्या तत्त्वज्ञो महाबल पराक्रमः। काराग्रह विमोक्ता च श्रृंखला बंधमोचकः। सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान्। वानरः केसरी सुतः सीताशोक निवारकः। अंजना गर्भ संभूतो बालार्क सदृशाननः। विभीषण प्रियकरो दशग्रीव कुलांतकः। लक्ष्मण प्राणदाता च वज्रकायो महाद्युतिः। चिरंजीवी राम भक्तो दैत्य कार्य विघातकः। अक्षहंता कांचनाभः पंचवक्त्रो महातपाः। लंकिणी भंजनः श्रीमान् सिंहिका प्राणभंजनः। गंधमादन शैलस्थो लंकापुर विदाहकः। सुग्रीव सचिवो धीरः शूरो दैत्यकुलांतकः। सुरार्चितो महातेजा रामचूड़ामणिप्रदः। कामरूपी पिंगलाक्षो वार्धिमैनाकपूजितः। कबलीकृतमार्तंड मंडलो विजितेन्द्रियः। राम सुग्रीव संधाता महिरावण मर्दनः। स्फटिकाभो वागधीशो नवव्याकृति पंडितः। चतुर्बाहुर्दीन बंधुर महात्मा भक्तवत्सलः। संजीवनन गाहर्ता सुचिर्वाग्मी दृढ़व्रतः। कालनेमि प्रबंधनो हरिमर्कट मर्कटः। दान्तः शान्तः प्रसन्नात्मा शतकंठ मदापहृत। योगी राम कथालोलः सीतान्वेषण पंडितः। वज्रदष्टो वज्रनखो रुद्रवीर्य समुद्भवः। इंद्रजित् प्रहितामोघ ब्रह्मास्त्र विनिवारकः। पार्थध्वजाग्र संवासी शरपंजर भेदकः। दश बाहुर्लोक पूज्यो जाम्बवत् प्रीतिवर्धनः। सीता समेत श्रीराम पाद सेवा धुरंधरः। इत्येवं श्री हनुमतो नाम्नामष्टोत्तरं शतम्। यः पठे शृणुया नित्यं सर्वान् कामान् वाप्नुयात्। आंजनेयो महावीरो हनुमान मारुतात्मजः। तत्वज्ञान प्रदः सीता देवी मुद्रा प्रदायकः। अशोकवनिकाच्छेत्ता सर्वमाया विभञ्जनः। सर्वबन्ध विमोक्ता च रक्षो विध्वंसकारकः। परविद्या परिहारः परशौर्य विनाशनः। परमंत्र निराकर्ता परयंत्र प्रभेदकः। सर्वग्रह विनाशी च भीमसेन सहायकृत्।
सर्वदुःखहरः सर्व लोकचारी मनोजवः पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः काराग्रहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्ननगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमिप्रबन्धनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठ मदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी शरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीता समेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं यः पठे शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेनसहायकृत् सर्वदुःखहरः सर्व लोकचारी मनोजवः पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानशिखोज्ज्वलः
गंधर्व विद्या तत्त्वज्ञो महाबल पराक्रमः काराग्रह विमोक्ता च श्रृंखला बंधमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरी सुतः सीताशोक निवारकः अंजना गर्भ संभूतो बालार्क सदृशाननः विभीषण प्रियकरो दशग्रीव कुलांतकः लक्ष्मण प्राणदाता च वज्रकायो महाद्युतिः चिरंजीवी राम भक्तो दैत्य कार्य विघातकः अक्षहंता कांचनाभः पंचवक्त्रो महातपाः लंकिणी भंजनः श्रीमान् सिंहिका प्राणभंजनः गंधमादन शैलस्थो लंकापुर विदाहकः सुग्रीव सचिवो धीरः शूरो दैत्यकुलांतकः सुरार्चितो महातेजा रामचूड़ामणिप्रदः कामरूपी पिंगलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्तण्ड मंडलो विजितेन्द्रियः रामसुग्रीव संधाता महिरावणमर्दनः स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर् महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमि प्रबन्धनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठ मदापहृत् योगी रामकथालोलः सीतान्वेषण पंडितः वज्रदष्टो वज्रनखो रुद्रवीर्य समुद्भवः इंद्रजित् प्रहितामोघ ब्रह्मास्त्र विनिवारकः पार्थध्वजाग्र संवासी शरपंजर भेदकः दशबाहुर्लोक पूज्यो जाम्बवत् प्रीतिवर्धनः सीता समेत श्रीराम पाद सेवा धुरंधरः इत्येवं श्री हनुमतो नाम्नामष्टोत्तरं शतं यः पठे शृणुया नित्यं सर्वान् कामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेत्ता सर्वमाया विभंजनः सर्वबंध विमोक्ता च रक्षो विध्वंसकारकः परविद्या परिहारः परशौर्य विनाशनः परमंत्र निराकर्ता परयंत्र प्रभेदकः सर्वग्रह विनाशी च भीमसेन सहायकृत् सर्व दुख हरः सर्व लोकचारी मनोजवः पारिजातद्रमूलस्थः सर्वमंत्र स्वरूपवान् सर्वतंत्र स्वरूपी च सर्वयंत्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्व विद्या संपत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् संचलद्वाल सन्नद्ध लंबमान शिखोज्ज्वलः गंधर्व विद्या तत्त्वज्ञो महाबल पराक्रमः काराग्रह विमोक्ता च श्रृंखला बंधमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरी सुतः सीताशोक निवारकः अंजना गर्भ संभूतो बालार्क सदृशाननः विभीषण प्रियकरो दशग्रीव कुलांतकः लक्ष्मण प्राणदाता च वज्रकायो महाद्युतिः चिरंजीवी राम भक्तो दैत्य कार्य विघातकः अक्षहंता कांचनाभः
पंचवक्त्रो महातपाः लंकिणी भंजनः श्रीमान् सिंहिका प्राणभंजनः गंधमादन शैलस्थो लंकापुरविदाहकः सुग्रीव सचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिंगलाक्षो वार्धिमैनाकपूजितः कवलीकृतमार्तण्ड मंडलो विजितेन्द्रियः रामसुग्रीव संधाता महिरावणमर्दनः स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्ननगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमि प्रबन्धनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठ मदापहृत् योगी रामकथालोलः सीतान्वेषण पंडितः वज्रदष्टो वज्रनखो रुद्रवीर्य समुद्भवः इंद्रजित् प्रहितामोघ ब्रह्मास्त्र विनिवारकः पार्थध्वजाग्र संवासी शरपंजर भेदकः दशबाहुर्लोक पूज्यो जाम्बवत् प्रीतिवर्धनः सीता समेत श्रीराम पाद सेवा धुरंधरः इत्येवं श्री हनुमतो नाम्नामष्टोत्तरं शतं यः पठे शृणुया नित्यं सर्वान् कामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेत्ता सर्वमाया विभंजनः सर्वबंध विमोक्ता च रक्षो विध्वंसकारकः परविद्या परिहारः परशौर्य विनाशनः परमंत्र निराकर्ता परयंत्र प्रभेदकः सर्वग्रह विनाशी च भीमसेन सहायकृत् सर्व दुख हरः सर्व लोकचारी मनोजवः पारिजातद्रमूलस्थः सर्वमंत्र स्वरूपवान् सर्वतंत्र स्वरूपी च सर्वयंत्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्व विद्या संपत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् संचलद्वाल सन्नद्ध लंबमान शिखोज्ज्वलः गंधर्व विद्या तत्त्वज्ञो महाबल पराक्रमः काराग्रह विमोक्ता च श्रृंखला बंधमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरी सुतः सीताशोक निवारकः अंजना गर्भ संभूतो बालार्क सदृशाननः विभीषण प्रियकरो दशग्रीव कुलांतकः लक्ष्मण प्राणदाता च वज्रकायो महाद्युतिः चिरंजीवी राम भक्तो दैत्य कार्य विघातकः अक्षहंता कांचनाभः पंचवक्त्रो महातपाः लंकिणी भंजनः श्रीमान् सिंहिका प्राणभंजनः गंधमादन शैलस्थो लंकापुरविदाहकः सुग्रीव सचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिंगलाक्षो वार्धिमैनाकपूजितः कवलीकृतमार्तण्ड मंडलो विजितेन्द्रियः रामसुग्रीव संधाता महिरावणमर्दनः स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः
चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्ननगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमि प्रपथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठ मदापहृत् योगी रामकथालोलः सीतान्वेषण पंडितः वज्रदष्टो वज्रनखो रुद्रवीर्य समुद्भवः इंद्रजित् प्रहितामोघ ब्रह्मास्त्र विनिवारकः पार्थध्वजाग्र संवासी शरपंजर भेदकः दशबाहुर्लोक पूज्यो जाम्बवत् प्रीतिवर्धनः सीता समेत श्रीराम पाद सेवा धुरंधरः इत्येवं श्री हनुमतो नाम्नामष्टोत्तरं शतं यः पठे शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्।